अथैकनवतितमः सर्गः। कृतबुद्धिम् निवासाय तत्रैव समुनिस्तदा भरतम् केकयीपुत्रमातिथ्येन न्यमन्त्रयत्। अब्रवीद्भरतस्त्वेनम् नन्विदम् भवता कृतम् पाद्यमर्घ्यमथातिथ्यम् वने यदुपपद्यते। अथोवाच भरद्वाजो भरतम् प्रहसन्निव जाने त्वाम् प्रीतिसंयुक्तम् तुष्येस्त्वम् येन केनचित्। सेनायास्तु तवैवास्याः कर्तुमिच्छामि भोजनम् मम प्रीतिर्यथा रूपा त्वमर्हो मनुजर्षभा। किमर्थम् चापि निक्षिप्य दूरे बलमिहागतः कस्मान्नेहोपयातोऽसि सबलः पुरुषर्षभा। भरतः प्रत्युवाचेदम् प्राञ्जलिस्तम् तपोधनम् न सैन्येनोपयातोऽस्मि भगवन् भगवद्भयात्। राज्ञा हि भगवन्नित्यम् राजपुत्रेण वा तथा यत्नतः परिहर्तव्या विषयेषु तपस्विनः। वाजिमुख्या मनुष्याश्च मत्ताश्च वरवारणाः प्रच्छाद्य भगवन् भूमिम् महतीमनुयान्ति माम्। ते वृक्षानुदकम् भूमिमाश्रमेषूटजांस्तथा न हिंस्युरिति तेनाहमेक एवागतस्ततः। आनीयतामि तस्येनेत्याज्ञप्तः परमर्षिणा तथानुचक्रे भरतः सेनायाः समुपागमम्। अग्निशालाम् प्रविश्याथ पीत्वापः परिमृज्य च आतिथ्यस्य क्रियाहेतोर्विश्वकर्माणमाह्वयत्। आह्वये विश्वकर्माणमहम् त्वष्टारमेव च आतिथ्यम् कर्तुमिच्छामि तत्र मे संविधीयताम्। आह्वये लोकपालाम् स्त्रीन् देवान् शक्रपुरोगमान् आतिथ्यम् कर्तुमिच्छामि तत्र मे संविधीयताम्। प्राक् स्रोतसश्च या नद्यस्तिर्यक् स्रोतस एव च पृथिव्यामन्तरिक्षे च समायान् त्वद्य सर्वशः। अन्याः स्रवन्तु मैरेयम् सुरामन्याः सुनिष्ठिता अपराश्चोदकम् शीतमिक्षुकाण्डरसोपमम्। आह्वये देवगन्धर्वान् विश्वावसुहाहुहून् तथैवाप्सरसो देवगन्धर्वैश्चापि सर्वशः। घृताचीमथ विश्वाचीम् मिश्रकेशीमलम्बुषाम् नागदत्ताम् च हेमाम् च सोमामद्रिकृतस्थलीम्। शक्रम् याश्चोपतिष्ठन्ति ब्रह्माणम् याश्च भामिनीः सर्वास्तुम्बुरुणा सार्धमाह्वये सपरिच्छदाः। वनम् कुरुष यद्दिव्यम् वासो भूषणपत्रवत् दिव्यनारीफलम् शश्वत्तत्कौबेरमिहैव तु। इह मे भगवान् सोमो विधत्तामन्नमुत्तमम् भक्ष्यम् भोज्यम् च चोष्यम् च लेह्यम् च विविधम् बहु। विचित्राणि च माल्यानि पादपप्रच्युतानि च सुरादीनि च पेयानि मांसानि विविधानि च। एवम् समाधिना युक्तस्तेजसा प्रतिमेन च शिक्षास्वरसमायुक्तम् सुव्रतश्चाब्रवीन्मुनिः। मनसाध्यायतस्तस्य प्राङ्मुखस्य कृताञ्जलेः आजग्मुस्तानि सर्वाणि दैवतानि पृथक् पृथक्। मलयम् दर्दुरम् चैव ततः स्वेदनुदोनिलः उपस्पृश्य ववौ युक्त्या सुप्रियात्मा सुखम् शिवः। ततोऽभ्यवर्षन्त घना दिव्याः कुसुमवृष्टयः देवदुन्दुभिघोषश्च दिक्षु सर्वासु शुश्रुवे। प्रभवश्चोत्तमावाताननृतुश्चाप्सरो गणाः प्रजगुर्देव गन्धर्वा वीणाः प्रमुमुचुः स्वरान्। सशब्दोद्याम् च भूमिम् च प्राणिनाम् श्रवणानि च विवेशोच्चावचः श्लक्ष्णः समोलयगुणान्वितः। तस्मिन्नेवम् गते शब्दे दिव्ये श्रोत्रसुखे नृणाम् ददर्श भरतम् सैन्यम् विधानम् विश्वकर्मणः। बभूव हि समाभूमिः समन्तात् 5 योजनम् शाद्वलैर्बहुभिश्चन्ना नीलवैडूर्यसन्निभैः। तस्मिन् बिल्वाः कपित्थाश्च पनसा बीजपूरकाः आमलक्यो बभूवुश्च चूताश्च फलभूषिताः। उत्तरेभ्यः कुरुभ्यश्च वनम् दिव्योपभोगवत् आजगामनदी सौम्या तीरजैर्बहुभिर्वृता
चतुःशालानि शुभ्राणि शालाश्च गजवाजिनाम् हर्म्यप्रासादसंयुक्ततोरणानि शुभानि च सितमेघनिभम् चापि राजवेश्मसुतोरणम् शुक्लमाल्यकृताकारम् दिव्यगन्धसमुक्षितम् चतुरस्रमसंवाधम् शयनासनयानवत् दिव्यैः सर्वरसैर्युक्तम् दिव्यभोजनवस्त्रवत् उपकल्पितसर्वान्नम् धौतनिर्मलभाजनम् क्लुप्तसर्वासनम् श्रीमत्स्वास्तीर्णशयनोत्तमम् प्रविवेश महाबाहुरनुज्ञातो महर्षिणा वेश्मतद्रत्नसम्पूर्णम् भरतः कैकयीसुतः अनुजग्मुश्च ते सर्वे मन्त्रिणः स पुरोहिताः बभूवुश्च मुदा युक्तास्तम् दृष्ट्वा वेश्मसंविधिम् तत्र राजासनम् दिव्यम् व्यजनम् छत्रमेव च भरतो मन्त्रिभिः सार्धमभ्यवर्तत राजवत् आसनम् पूजयामास रामायाभिप्रणम्य च बालव्यजनमादाय न्यषीदत् सचिवासने आनुपूर्व्यान्निषेदुश्च सर्वे मन्त्रिपुरोहिताः ततः सेनापतिः पश्चात् प्रशास्ता च न्यषीदत ततस्तत्र मुहूर्तेन नद्यः पायसकर्दमाः उपातिष्ठन्त भरतम् भरद्वाजस्य शासनात् आसामुभयतः कूलम् पाण्डुमृत्तिकलेपनाः रम्याश्चावसथा दिव्या ब्राह्मणस्य प्रसादजाः तेनैव च मुहूर्तेन दिव्याभरणभूषिताः आगुर्विंशतिसाहस्रा ब्रह्मणा प्रहिता स्त्रियः सुवर्णमणिमुक्तेन प्रवालेन च शोभिताः आगुर्विंशतिसाहस्राः कुबेरप्रहिता स्त्रियः याभिर्गृहीतः पुरुषः सोन्माद इव लक्ष्यते आगुर्विंशतिसाहस्रा नन्दनादप्सरोगणाः नारदस्तुम्बुरुर्गोपः प्रभया सूर्यवर्चसः एते गन्धर्वराजानो भरतस्याग्रतो जगुः अलम्बुषा मिश्रकेशी पुण्डरीकाथ वामना उपानृत्यन्त भरतम् भरद्वाजस्य शासनात् यानि माल्यानि देवेषु यानि चैत्ररथे वने प्रयागेतान्यदृश्यन्त भरद्वाजस्य तेजसा बिल्वामार्दङ्गिका आसन् क्षम्याग्राहा बिभीतकाः अश्वत्थानर्तकाश्चासन् भरद्वाजस्य तेजसा ततः सरलतालाश्च तिलकाः सतमालकाः प्रहृष्टास्तत्र सम्पेतुः कुब्जा भूत्वाथ वामनाः चिंशपामलकीजम्बूर्याश्चान्याः काननेलताः मालती मल्लिका जातिर्याश्चान्याः काननेलताः प्रमदा विग्रहम् कृत्वा भरद्वाजाश्रमे वसन् सुराम् सुरापाः पिबत पायसम् च बुभुक्षिताः मांसानि च सुमेध्यानि भक्ष्यन्ताम् यो यदिच्छति उच्छोद्य स्नापयन्ति स्म नदीतीरेषु वल्गुषु अप्येकमेकम् पुरुषम् प्रमदाः सप्त चाष्ट च संवाहन्त्यः समापेतुर्नार्यो विपुललोचनाः परिमृज्य तदान्योन्यम् पाययन्ति वराङ्गनाः हयान् गजान् खरानुष्ट्रांस्तथैव सुरभेः सुतान् अभोजयन् वाहनपास्तेषाम् भोज्यम् यथाविधि इक्षूंश्च मधुलाजांश्च भोजयन्ति स्म वाहनान् इक्ष्वाकुवरयोधानाम् चोदयन्तो महाबलाः नाश्वबन्धोऽश्वमाजानान्न गजम् कुञ्जरग्रहः मत्तप्रमत्तमुदिता सा च मोस्तत्र सम्बभौ तर्पिताः सर्वकामैश्च रक्तचन्दनरूषिताः अप्सरोगणसंयुक्ताः सैन्या वाचमुदीरयन् नैवायोध्याम् गमिष्यामो न गमिष्याम दण्डकान् कुशलम् भरतस्यास्तु रामस्यास्तु तथा सुखम् इति पादातयोधाश्च हस्त्यश्वारोहबन्धकाः अनाथास्तम् विधिम् लब्ध्वा वाचमेतामुदीरयन् सम्प्रहृष्टा विनेदुस्ते नरास्तत्र सहस्रशः भरतस्यानुयातारः स्वर्गोऽयमिति चाब्रुवन् नृत्यन्तश्च हसन्तश्च गायन्तश्चैव सैनिकाः समन्तात्परिधावन्तो माल्योपेताः सहस्रशः
ततो भुक्तवताम् तेषाम् तदन्नममृतोपमम् दिव्यानुद्वीक्ष्य भक्ष्यांस्तानभवद्भक्षणे मतिः प्रेष्याश्चेट्यश्च वध्यश्च बलस्थाश्चापि सर्वशः बभूवुस्ते भृशम् प्रीताः सर्वे चाहतवाससः कुञ्जराश्च खरोष्ट्राश्च गोश्वाश्च मृगपक्षिणः बभूवुः सुभृतास्तत्र नातो ह्यन्यमकल्पयत् नाशुक्लवासास्तत्रासीत् क्षुधितो मलिनोऽपि वा रजसाध्वस्तकेशो वा नरः कश्चिददृश्यत आजैश्चापि च वाराहैर्निष्ठानवरसञ्चयैः फलनिर्यूहसंसिद्धैः सूपैर्गन्धरसान्वितैः पुष्पध्वजवतीः पूर्णाः शुक्लस्यान्नस्य चाभितः ददृशुर्विस्मितास्तत्र नरालौहीः सहस्रशः बभूवुर्वनपार्श्वेषु कूपाः पायसकर्दमाः ताश्च कामदुघा गावो द्रुमाश्चासन्मधुच्युतः वाप्यो मैरेयपूर्णाश्च मृष्टमांसचयैर्वृताः प्रतप्तपिठरैश्चापि मार्गमायूरकौक्कुटैः पात्रीणाम् च सहस्राणि स्थालीनाम् नियुतानि च न्यर्बुदानि च पात्राणि शातकुम्भमयानि च स्थाल्यः कुम्भ्यः करम्भ्यश्च दधिपूर्णाः सुसंस्कृताः यौवनस्थस्य गौरस्य कपित्थस्य सुगन्धिनः ह्रदाः पूर्णारसालस्य दध्नश्वेतस्य चापरे बभूवुः पायसस्यान्ये शर्कराणाम् च सञ्चयाः कल्कांश्चूर्णकषायांश्च स्नानानि विविधानि च ददृशुर्भाजनस्थानि तीर्थेषु सरिताम् नराः शुक्लानंशुमतश्चापि दन्तधावनसञ्चयान् शुक्लांश्चन्दनकल्कांश्च समुद्रेष्ववतिष्ठतः दर्पणान् परिमृष्टांश्च वाससाम् चापि सञ्चयान् पादुकोपानहम् चैव युग्मान्यत्र सहस्रशः आञ्जनीः कङ्कतान् कूर्चांश्छत्राणि च धनूंषि च मर्मत्राणानि चित्राणि शयनान्यासनानि च प्रतिपानह्रदान् पूर्णान् खरोष्ट्रगजवाजिनाम् अवगाह्य सुतीर्थांश्च ह्रदान् सोत्पलपुष्करान् आकाशवर्णप्रतिमान् स्वच्छतोयान् सुखोप्लवान् नीलवैदूर्यवर्णांश्च मृदून्यवससञ्चयान् निर्वापार्थम् पशूनाम् ते ददृशुस्तत्र सर्वशः यस्मयन्तमनुष्यास्ते स्वप्नकल्पम् तदद्भुतम् दृष्ट्वातिथ्यम् कृतम् तादृग्भरतस्य महर्षिणा इत्येवम् रममाणानाम् देवानामिव नन्दने भरद्वाजाश्रमे रम्ये सारात्रिर्व्यत्यवर्तत प्रतिजग्मुश्च तानद्यो गन्धर्वाश्च यथागतम् भरद्वाजमनुज्ञाप्य ताश्च सर्वावराङ्गनाः तथैव मत्ता मदिरोत्कटानरास्तथैव दिव्यागरुचन्दनोक्षिताः तथैव दिव्या विविधास्रगोत्तमाः पृथग्विकीर्णामनुजैः प्रमर्दिताः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 91तमः सर्गः।